स्करविष्टराय हे देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टि स्थिति प्रलय केलिषु संस्थिताय तस्यै नमस्ते भुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै नमोऽस्तु रमणीयगुणानवाय शक्त्यै नमोऽस्तु सतपत्रनिकेतनाय पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकनिवारणाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि भवानि सरोरुहाक्षि वन्दनानि दुरिताहरणोद्यतानि मामेव मानुरनिशां कलयन्तु मान्ये यद्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदा सन्तनोति वचनाङ्गमान् त्वं मुरारिहृदयेश्वरी भजे सरसिजनिलये सरोजहस्ते धवलतमां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरी प्रसीद मे हस्ते कनककुम्भमुखावश्रेष्ठ सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाकिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाय स्तुवन्ति ये स्तुतिभिर्मुदिरन्वः त्रैमयं त्रिभुवनमातरं गुणाधिका गुरुतर भाग्यभागिनो भवन्ति ते देव विबोधभाविता